शान्तिपाठः। ॐ सन्नो मित्रः संवरुणः सन्नो भवत्वर्यमा सन्नः इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ सन्नो मित्रः संवरुणः सन्नो भवत्वर्यमा सन्नः इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मवादिशं ऋतमवादिशं सत्यमवादिशं तन्मामावीत् तद्वक्तारमावीत् आविन्माम् आविद्वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ सहनाववतु सह नो भुनक्तु सह वीर्यकरवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमो वाचे या चोदिता या चानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचसपतये नमः ऋषिभ्यो मन्त्रकृद्भ्यो मन्त्रपदेभ्यो मामामृखयो मन्त्रकृतो मन्त्रपतयः परादुर्माहमृषीन् मन्त्रकृतो मन्त्रपतिन् परादां विश्वदेवीं वाचमोद्यासं शिवामदस्तां जुष्टां देवेभ्यः शर्ममेत्योः शर्म पृथिवी सर्वविश्वमिदं जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्मा प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा अहमिदम् उपस्तरणम् उपस्तरणम् उपस्तरणं मे प्रजायै पशूनां भूयादुपस्तरणं हं प्रजायै पशूनां भूयाशं प्राणापानो मृत्योर्मापातं प्राणापानो मामाहाशिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतिं देवेभ्यो वाचमुद्यासं शुश्रूषेण्यं मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु। ॐ शान्ति शान्ति शान्तिः। ॐ तच्छं योरावृणीमहि ज्ञातुं यज्ञाय ज्ञातुं यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं सन्नो अस्तु द्विपदे सञ्चतुष्पदे। ॐ शान्ति शान्ति शान्तिः।